शुद्धाय समुपस्थितम् दैत्य समागम्य द्रष्टुमव्यागतोरणम् उपागम्य ब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाभागो शृणु गुह्यं सनातनम् येन सर्वानरीन् वत्स समरे विजयिष्यसि आदित्य हृदयं पुण्यं सर्वचत्रुविनाशनम् जयावगं जपेन्नित्यम् अक्षय्यं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् विवस्वन्दम् भास्करम् भुवनेश्वरम् सर्वदेवात्मगोहेशः तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो रणदः कालो यमः सोमो यमापतिः पितरो साध्य ह्यश्विनौ मरुदो मनुः वायुवह्नि प्रजा प्राणः उरुकर्ता प्रभाकरः आदित्य सविदा सूर्यः गगपूषा कभस्तिमान् सुवर्ण सदृशो भानुः हिरण्यरेता दिवाकरः सहस्रार्ची सप्त सक्तिर्मरीचिमान् तिमिरोन्मदन शम्भुः दष्टा मार्ताण्डलंशुमान् हिरण्यगर्भशिशिरः तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खशिशिरनाशनः व्योमनादस्तमो वेदी ऋग्यजुस्सामवारगः मित्रो विन्ध्यवीदिप्लवङ्गमः आतपीमण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेज रक्त सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते श्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय शारङ्गाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाय चुदेशाय सूर्यायादित्यवर्चसे वासवते सर्वभक्षाय रौद्राय वपुषे नमः तमोज्ञाय हिमज्ञाय शत्रुज्ञायामितात्मने कृतज्ञाय देवाय ज्योतिषां पदये नमः तप्तसामीकराभाय मन्नये विश्वकर्मणे नमस्तोमभिनिज्ञाय ऋषये लोकसाक्षिणे नाशयद्येष वै भूतम् तदेव सुदति प्रभुः पायत्येष तपद्येष वर्षत्येष तपस्तिभिः येष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः येष
गोत्रं च अलं शैवाग्निहोत्रिणा वेदाश्च घृतवश्चैव रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः येन मावच्छु कृच्छ्रेषु कान्तारेषु पयेषु च कीर्तयन् पुरुषः कश्चित् नावसीदधी राघव युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्त्वा तदागस्यो जगाम च यदा गतम् एतत् श्रुत्वा महातेज नष्टशोको भवत्तदा तारयामास सुप्रीतो राघव प्रयदात्मवान् आदित्यं प्रेक्ष्य जप्त्वात् परं हर्षमवाप्तवान् त्रिराशम्य शुषिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य दृष्टात्मा युद्धाय समुपागतम् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अधरविरवदन् निरीक्ष्य रामम् मुदिदमनाः परमं प्रकृष्यमाणः निशिचरपति संक्षयं विदित्वा सुरगणमध्यगतो वजस्परेति बाणो भास्करमार्ताण्ड षण्डरश्मे दिवाकर आयुरारोग्यमैश्वर्यं श्रियं पुत्रांश देहि मे आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते सप्ताश्वरदमारूढं सर्वलोकपितामहं श्वेतपद्मदामदेवं तं सूर्यं प्रणमाम्यहं लोहितं व्रतमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहं त्रैगुण्यं च महाशूरं ब्रह्म विष्णुमहेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहं ब्रह्मिदं तेजपुञ्जं च वायुकाशमेव च प्रभुस्त्वं सर्वलोकानां तं सूर्यं प्रणमाम्यहं बन्दूकपुष्पसङ्काशं हारकुण्डलभूषितम् एकचक्ररथं देवं तं सूर्यं प्रणमाम्यहं तं सूर्यं लोककर्तारं महातेजस्प्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहं तं सूर्यं जगदाम्यान प्रकाशं च मोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्।